अध पुरुषसूक्तः ॐ सहस्रशीर्षा पुरुषः सहस्राक्षः स सभुमिं विश्वतो भृत्वा अत्यतिष्टदशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्छम् उदामृतत्वस्येषानः यतन्नेनातिरोहदीं एतावानस्य महिमाम् अधो ज्यायागश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृदं दिवीं पुरुषः पादो अस्येहाभवात्पुनः ततो विश्वं व्यक्रामत् सासनानसने अभिं तस्माद् विराडजायत विराजो अधिपूरुषः स जातो अत्यरिच्छत पश्चात् भूमिमतो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वतां वसन्दो अस्यासीताज्यम् ग्रीष्म यद्मशरद्विहीं सप्तास्यासन् परिदयः त्रिशब्दसमिधकृताः देवा यद्यज्ञं तन्पानाः अबद्रन् पुरुषं पशुं तं यज्ञं परिगिषे प्रोक्षन् पुरुषं जातमग्रदः तेन देवा अयजन्ताम् साद्या ऋषयश्च ये तस्माद्यज्ञा सर्वभूदः संवृतं वृषधाज्यं पशुगस्तागश्चक्रे वायव्याने आरण्यान्ध्राम्याश्च ये तस्माद्यज्ञा सर्वभूदः ऋचसामाणिजग्गिरे छन्दागुंसिजज्ञिरे तस्मात् यजुस्तस्मादजायत तस्मात् श्वा अजायन्त एकेशोभयादः गावोगजज्ञिरे तस्मात् तस्माज्जाता अजा वयः यत्पुरुषं व्यददुः कदिदाव्यकल्पयन् मुघं किमस्य कौ बाहु कावूरूपादा उच्छेदे ब्रह्मणो अस्य मुखमासीत् बाहुराजञ्जकृतः ऊरू ततस्य यद्वैषः मद्भ्यागुं अजायत चन्द्रमा मनसो जातः सक्षो सूर्योऽजायत मुघादिन्द्रश्चाग्न्यश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षं सेर्ष्णोऽध्यौ समवर्तत बद्ध्याम्भूमेद्विश्रोत्रा आद् तदा लोगागम् अगल्पयन् वेदागमेदं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु भारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा विवदनदास्ते धाता पुरस्ताद्यमुदा जहार चक्रप्रविद्वान् प्रतिसच्चतस्रः तमेवं या विद्वान् इह भवति अयनाय विद्यते यज्ञेन देवाः तानि दर्माणि प्रथमान् ज्यासन् देहनागमभिमानः सचन्ते यत्र पूर्दे साध्या सन्ति देवाः ॐ नमो नारायणाय अद्भ्यस्सम्भोधपृथिव्यैरसाश्च विश्वकर्मण समवर्तदाति तस्य त्वष्ठा तत्पुरुषस्य विश्वमाजानमग्रे वेदागमेदं पुरुषं महान्तम् आदित्यवर्णं तमस तमेवं विद्वानमृद इह भवति नान्यप्पन्धा विद्यते यनाय प्रजापदेक्षर्दिगर्भे अन्धः अजायमानो बहुधा विजायते तस्य धीरा परिजानन्ति योनिं मरीचीणां पदमिच्छन्ति भेदसः यो देवेभ्य आदपति पुरोहितः ऊद्भो यो देवेभ्यो देवे जातः नमो ब्राह्मये रुचं भ्रामं जनयन्तः देवा अग्रे तदक्रुवन् यस्त्वैवं भ्रा मनो विद्याद् तस्य देवा असंवचे एते दे लक्ष्मीश्च वध्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनो व्याप्तम् इष्टं मनिषान अमुं वनिषान सर्वं मनिषाणाम् ॐ शान्ति शान्ति शान्तिः ॐ तच्छं जोरावृणीमहे घातुं यज्ञाय घातुं यज्ञपतये दैवी स्वस्तिरस्तुनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं चिघातुभेषजम् शं नो अस्तु द्विभते ए सञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः